व्याख्या मुद्रां करसरसयै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। णौ यत्कर्म णौ चेत् सकर्ता नाध्याने इति सूत्रस्य व्याख्यानं प्रचलति। पूर्वदिने किम् एतस्य सूत्रस्य स्वरूपं किञ्चोदाहरणं कथम् उदाहरणम् एतस्य सम्पद्यते तत्सर्वं व्याख्यातम्। अथ च अत्र सूत्रे णेरात्मने पदविधाने णन्तस्य कर्मणः तस्त्रोपलब्धिः इत्यर्थः हि सर्वप्रसङ्गः इति वार्तिकद्वयस्य आवश्यकता अस्ति न वा इति विषये विचार्य अनन्तरं भाष्यकारेण सूत्रेणैव सर्वं साधितम्। अतः एतद्वार्तिकद्वयस्य आवश्यकता नास्ति इति प्रतिपादितं भगवता भाष्यकारेण। अधुना विचारः भवति एतत् सूत्रम् आवश्यकम् अस्ति न वा इति विषये वयं विचारं कुर्मः। तत्र एवम् अस्ति, विचारः भवति यद्येवं कर्मकर्ता अयं भवति तत्र कर्मकर्तृत्वात् सिद्धम्। तात्पर्यं किमस्ति? यस्मिन् वाक्ये कर्मकर्ता भवति तत्रैव अनेन सूत्रेण तावत् आत्मपदनियमनं क्रियते। यथा तत्र उदाहरणानि दत्तानि। पश्यन्ति भवं भक्ताः तत्र प्रेरणांश त्यागे पश्यति भवः इति भवति। तस्मात् पुनः प्रेरणार्थे णिच् सति दर्शयन्ति भवं भक्ताः इति रूपं जायते। तत्र प्रेरणांश त्यागे दर्शयते भवः इति रूपं जायते। अत्र भवः यदा कर्ता भवति तदनन्तावस्थायाम् अत्र अनेन प्रकृतसूत्रेण अनेन सूत्रेण अत्र आत्मपदनियमनं जायते। एवं यदा कर्मकर्ता भवति तदा एतस्य सूत्रस्य प्रयोजनं सिद्ध्यति। दर्शयते भवः इत्यादौ। एवं तत्र हस्ति विषये प्रयोगः समागतः। यस्य भाष्यकारः उदाहरणं दत्तं तत्र आरोह्यते हस्ति इति उदाहरणं दत्तमस्ति। सर्वत्र अण्यन्तावस्थायां यदा यः धातुः भवति तत्र अण्यन्तावस्थायाः कर्म च अण्यन्तावस्थायां कर्ता भवति तदा एतत् सूत्रस्य प्रयोजनं जायते। फलतः अत्र एतस्य पृथक् सूत्रस्य का आवश्यकता? यतोहि अत्र कर्मवत् कर्मणा तुल्यक्रिया इति सूत्रेणैव अत्र आत्मपदस्य विधानं भवितुमर्हेत्। कर्मकर्तृक्रिया किमर्थं पृथक्तया एतस्य सूत्रस्य प्रयोजनं वर्तते इति विषये प्रश्नः वर्तते। एतस्य स्वरूपं सर्वं कैयटः विस्तरेण व्याख्याति। किं कथयति कैयटः? एतावदुच्यते
यथा लुनाति केदारम देवदत्तः लूयते केदारः स्वयमेव इत्यादौ केदारः कर्मकर्ता तथा ण्यन्तेऽपि भवति लाभयते केदारः स्वयमेव। एवं अत्र विचारः जाता है। लुनाति देवदत्तम केदारः यः देवदत्तः केदारं लुनाति इति वाक्यं वर्तते। अत्र यदा अत्र सौकर्यातिशय द्वैतनाय केदारं निष्ठम यत् कर्म केदार निष्ठम यत् कर्म तस्य कर्तृत्वेन विवक्षा क्रियते तदा लूयते केदारः स्वयमेव इति वाक्यं जायते। तत्र चेत् ण्यन्ते क्रियते तदा केदारः अत्र लाभयते केदारः स्वयमेव इत्यत्र ण्यन्ते भवितुमर्हति। कथं भवितुमर्हति इति विषये उच्यते। लुनाति ही अत्र यह लू धातु यह वर्तते लूय छेदने। छेदनं नाम तत्र द्विधा भवने लुनाति द्विधा भवनं तत्र करोति। तत्रैव यदा लुनाति धातुः द्विधा भवनोपसर्जने द्विधा भावने वर्तते तदा लुनाति केदारं देवदत्तः इत्यस्य अर्थः भवति द्विधा भवन्तं द्विधा भावयति इति अर्थः जायते। कस्य लुनाति इत्यस्य यदा द्विधा भवने भवनोपसर्जने द्विधा भावने वर्तते लुनाति तदा लुनाति केदारं देवदत्तः इत्यस्य द्विधा भवन्तं द्विधा भावयति इति अर्थः भवति। यदा तु केदारः सौकर्यातिशय विवक्षायां देवदत्तस्य व्यापारः न विवक्षते तदा लुनातेः अर्थः कः स्यात् द्विधा भवनम् इत्येव स्यात् द्विधा रूपं स्यात्। कथमत्र लुनाति केदारः इति रूपं स्यात् उच्यते। द्विधा भवनमात्रे लुनातिः वर्तते अनेकार्थत्वात् धातूनां यदा धातूनां अनेके अर्थाः भवन्ति। कथं भवन्ति भिन्नाः एव धातवः भिन्नार्थाः भिन्नाः एव धातवः भिन्नार्थाः अर्थात् भिन्नाः एव धातवः भिन्नार्थाः भवन्ति। अयमपि तत्र एकः पक्षः वर्तते यथा पूर्वं विचारितमासीत् पीलुः फलं पीलुः वृक्षः। अत्र पीलु शब्दः वृक्षस्यापि वाचकः वर्तते फलस्यापि वाचकः वर्तते। तत्र केषाञ्चित् मतम् एतद् वर्तते यत्र पीलु शब्दः एकः एव नास्ति अपितु द्वौ पील शब्दौ वर्तेते। एकः वृक्षस्य वाचकः अपरश्च फलवाचकः। यतोहि अनयोः तत्र आनुपूर्वी एकैव वर्तते इति कृत्वा एकः एव पीलु शब्दः वृक्षस्य फलस्य चापि वाचकः इति उच्यते। एवं तत्र एकः एव धातु भिन्नेषु अर्थु वर्तते इति न अभी भिन्नार्थाः धातवः भिन्नेषु भिन्नेषु अर्थेषु वर्तन्ते किन्तु तेषाम् आनुपूर्वी एकैव वर्तते। अतः अत्र विचारः भवति यत् एकः एव धातुः बहुषु अर्थेषु वर्तते इति। अतएव अत्र कैयटेन उक्तं भिन्ना एव वा धातवः भिन्नार्थाः सारूप्यात् तत्त्वाध्यवसायः। सारूप्यात् नाम
अनुपूर्वीणाम एकत्वात् तेषां तत्पाध्यवसायः एकः एव शब्दः बहुर्थबोधकः एकः एव धातुः बहुर्थबोधकः इति व्यवहारः भवति। तत्र द्विधा भवने केदारस्य कर्तुः कर्मोत्करणतुल्यक्रिया इति कर्मकार्याणि अतिदिश्यन्ते। तो कर्मकार्याणि यदा अतिदिश्यन्ते तदा लूयते केदारः स्वयमेव इत्यादयः प्रयोगाः भवन्ति। अत्र स्वयं इति यत् पदं वर्तते अत्रापि स्वयं इत्यस्य यदा आत्मन इत्यर्थः यथा स्वं शब्दः अनेकार्थकः तत्र स्वशब्दः आत्मनः वाची आत्मीयवाची वर्तते। एवमेव तत्र अन्येषु अपि अर्थेषु वर्तते। तत्र सिद्धान्तकौमुद्यां विचारितम् अर्थ वर्तते स्वमज्ञातिधनाख्यायाम्। तत्र स्वशब्दः आत्मवाची आत्मीवाची ज्ञातिवाची धनवाची चतुर्षु अर्थेषु वर्तते। यदा सः आत्मवाची आत्मीयवाची भवति तत् सर्वनाम संज्ञा भवति इति उक्तं स्वमज्ञातधनाख्यायाम् इति सूत्र विषये। अतएव अत्र उच्यते यदा आत्मन इति इत्यर्थः स्वशब्दस्य वर्तते तदा आत्मापेक्षया कर्मत्वम् अस्त्येव लूयते केदारः स्वयमेव इत्यादिषु। अतः इत्येतावत् उदाहर्यं वर्तते। वृत्तिकाराः ये सन्ति वृत्तिकाराणां तु स्वयं इति वचनं कर्तृन्तर्व्युदास परं विज्ञेय। वृत्तिकार मते किमस्ति स्वम् इति यद् वर्तते तत् अन्यस्य कर्तुः अभावः भवतु अयमेव कर्ता भवतु एतस्य बोधकत्वेन तत्र उक्तं वर्तते। एवं तस्य स्वरूपमस्ति। अतएव उक्तं वृत्तिकाराणां तु स्वयं इति वचनं कर्तृन्तर अर्थात अन्यस्य कर्तुः व्युदासः अभावबोधकपरम् इति विज्ञेयं वर्तते। सैव कर्ता भवतु नाम। अथवा स्वयं इत्यनेन करणत्वम् आत्मनः प्रतिपाद्यते। आत्मनः करणत्वं प्रतिपाद्यते लूयते केदारः स्वयमेव इत्यादौ। न तु कर्तृत्वं नैव प्रतिपाद्यते। अर्थात मया केदारः लूयते इत्यर्थः। एवं रूपेण तस्य स्वरूपं सिद्ध्यति। ततः यदा द्विधा भवने तस्य लू धातुः शक्तिर्भवति। द्विधा भलं नृत्तेः लूनातेः देवदत्तादि प्रयोजक व्यापारे यदा णिच् उपपद्यते तदा यह एवार्थः लुनाति केदारं देवदत्तः इति यद्वर्तते स एव अर्थः लावयति केदारं देवदत्तः इत्यस्य भवति। पुनः केदारस्य सौकर्यातिशय विवक्षायाम् अविवक्षिते देवदत्तस्य व्यापारस्य यदा अविवक्षा भवति तदा द्विधा भवन मात्रं तत्र लावयतेः अर्थः संपद्यते। तदनन्तरं तत्र ततश्च य एवार्थः वर्तते लूयते केदारः स्वयमेव इत्यस्यैव स एव लावयते केदारः स्वयं इत्यस्य भवति। तात्पर्यमस्ति अत्रापि लुनाति केदारः स्वयमेव इति प्रथमः पक्षः। तत्र तन्निष्ठस्य प्रेरणार्थस्य त्यागे कर्मणः सौकर्यातिशय विवक्षायां तत्र लूयते केदारः स्वयमेव इति वाक्यं भवति। तस्मात् लूयते केदारः स्वयमेव इति वाक्यस्थात् लू धातुः यदा णिच् क्रियते तदा लावयते केदारः
देवदत्तेन इति रूपं जायते, लावयति केदारं देवदत्तः इति रूपं जायते। अनन्तरं तत्रापि सौर्कार्यते शय्याय, तत्र लावतेः लूनिष्ठ धातोः तत्र कर्तुः अव्यक्षा प्रेरणांशस्य अव्यक्षा क्रियते, तदा लावयते केदारः स्वयमेव इति वाक्यं भवति। अत्रापि प्रथमपक्षस्य तृतीयपक्षस्य च अर्थः तुल्यः, द्वितीयपक्षस्य चतुर्थपक्षस्य अर्थः तुल्यः। अतः अत्रापि लावयते केदारः स्वयमेव इत्यत्र कर्मोत्कर्मणतुल्य क्रिया इत्यनेन सूत्रेण अत्र स्यात् कर्ममद्भावः, तेन इत्थं सिद्ध्यति। अत्र प्रयोज्य प्रयोजक भाव निवृत्तौ णिचः अपि निवृत्तिः स्यात्, तेन लुयिते केदारः स्वयमेव इत्येव वाक्यं स्यात् इति यस्य कथनं तत्समीचीनं नास्ति। कथम्? उपाय निवृत्तौ अपि उपेय अनिवर्तनात्, उपायस्य निवृत्तौ अपि उपेयस्य निवृत्तिर् न भवति। यथा घट निर्माणे जाते उपाय भूतम यत चक्र चीवर कुलाल इत्यत्र चीवर इत्यस्य कदाचित् चीवरः दग्धः भवति, चीवरं दग्धं भवति, तदापि घटस्य तत्र अभावः न भवति। एवमेव तत्र ये हेतवः सन्ति, तत्र उपादान कारणं यदा नश्यति तदैव पूर्णरूपेण उपेयस्यापि नाशः भवितुमर्हति। यद् निमित्तकारणानि यानि सन्ति तेषां चेत् अभावः भवति, तदा तत्र कार्यस्य अभावः न भवति। एवं तथा स्वीकरणीयम्। अतएव उक्तमत्र उपाय निवृत्तौ अपि उपेय अनिवर्तनात् सिद्ध शब्द व्युत्पत्तये ही प्रकृति प्रत्यय विभाग कल्पना आश्रियते। अत्र कारणं किमस्ति? अत्र प्रकृति प्रत्यय विभागस्य कल्पना कुत्र भवति? सिद्ध शब्दस्य अर्थात् साधु शब्दस्य व्युत्पत्तये, सिद्ध शब्दः नाम साधु शब्दः, साधु शब्दस्य व्युत्पत्तये प्रकृति प्रत्यय विभाग कल्पना आश्रियते। अर्थस्य उपादानं त्यागश्च क्रियते, क्वचित् अर्थस्य उपादानं क्रियते, क्वचित् च त्यागः क्रियते। लौकिके तु व्यवहारे सौकर्या मात्र विवक्षायां तत्र लावयते केदारः स्वयमेव इत्यादि वाक्यस्य प्रयोगः जायते इति अत्र एव अस्ति। अत्र प्रमाणं किं वर्तते? अत्र भर्तृहरेः कारिका वर्तते। सः कथयति निवृत्त प्रेषणात् धातोः प्राकृतेऽर्थे णिजिच्यते। निवृत्त प्रेषणात् धातोः प्राकृतार्थे प्राकृतेऽर्थे तत्र णिच् उच्यते इति कथनं वर्तते। कर्मकर्तृ प्रक्रियाम् आदाय तेतत् पक्षाश्रयेण कर्मकर्ता व्याख्यातः भवति इति प्रथमः कल्पः। अपरः कल्पः वर्तते कश्चन कीदृशः सः? अत्रोच्यते लुनाति केदारं देवदत्तः इति प्रथमः पक्षः। अत्र लुनन्तं केदारं सौकर्यातिशयात् केदारः इति प्रयुज्यते केवलम्, अर्थात् देव लुनन्तं देवदत्तं सौकर्यातिशयात्। अत्र केदारनिष्ठं यत् तत्र केदार व्यापारे णिच् उपपद्यते, तदा लावयति केदारः देवदत्तेन इति स्वरूपं भवति। पुनः तावत् प्रयोज्य प्रयोजक भाव अविवक्षायां लावयते केदारः स्वयमेव इति भवति। तत्र पूर्व प्रक्रियाश्रयणे कर्मोत्कर्मणतुल्य क्रिया इति इत्यनेन सूत्रेण अत्र आत्मनेपदं सिद्ध्यति। यतो हि लावयति केदारं देवदत्तः इत्यत्र यस्मिन् लावयतौ धातौ
यादृशी क्रमावस्थायां केदारस्य द्विधा भवनो लक्षणः क्रिया वर्तते तस्मिन् एव धातौ तादृशी कर्तृवस्थायामपि सिद्धं भवति लावयते केदारः स्वयमेव इति। एवं द्वितीया तु प्रक्रिया सूत्रे तस्मिन् आरब्धे संभवति अत्र प्रदर्शितमस्ति, किन्तु अत्र कर्मद्भावः न भवति लावयति केदारः देवदत्तेन इत्यत्र तस्याम् अतएव तस्यां कर्मद्भावः न प्राप्नोति। यदा लावयतौ केदारस्य कर्मत्वाभावः भवति तदा कर्मणः समानधातोः तुल्यक्रियात्वाभावात् अत्र एतादृशी स्थितिः तिष्ठति। तात्पर्यमिदमस्ति प्रथमः पक्षः लुनाति केदारः देवदत्तः केदारं देवदत्तः इति। यदा देवदत्तस्य तत्र केदारनिष्ठस्य कर्मत्वस्य अविवक्षा क्रियते सौकर्यातिशय द्योतनाय तदा लुनाति केदारः लुनाति इति प्रयोगः भवति। यदा तत्र केदार व्यापारे पुनः णिच् तत्र प्रयुज्यते तदा लावयति केदारः देवदत्तेन इति भवति। निवृत्तप्रेषणात् तस्मादपि तत्र यदा कर्मणः अविवक्षा क्रियते तदा लावयते केदारः स्वयमेव इति वाक्यं भवति। कर्मत्करणतुल्यक्रिया इति सूत्रेण अत्र आत्मनेपदं जायते। इत्थं तत्र कैयटः व्याख्यातवान्। अत्र कुत्रापि यद्यपि नागेशभट्टोपि एतस्मिन् विषये भूयान् स्वकीयं विचारं प्रस्तुतवान्, तत्र भूयांसं विचारं कृतवान्, तथापि अत्र विस्तारभिया तन्नोच्यते। पुनः अत्र अग्रे विचार्यते भाष्यकारदृष्ट्या। भाष्यकारः कथयति भवतु भवता अत्र साधितं करोद्भावेन आत्मपद विधानं तेन लावयते केदारः स्वयमेव एवमेव तत्र आरोहयते हस्ति दर्शयते भवः इत्यादिषु सर्वेषु स्थलेषु कर्मत्करणतुल्यक्रिया इति सूत्रेण आत्मपदं भवितुमर्हति इति भवतः कथनमस्ति। किन्तु अत्रापि दोषः। कः दोषः? यतोहि यदा तत्र कर्मत्करणतुल्यक्रिया इति सूत्रेण कर्मवद्भावः भवता क्रियते तदाधारेण अत्र आत्मनेपदं भावकर्मणो इति सूत्रेण क्रियते। तन्नोचितं कथं? तत्र कर्मकर्तृत्वात् सिद्धमिति चेत् यक्षिणोः निवृत्त्यर्थं वचनम्। अर्थात कर्म तत्र अत्र कर्मोद्भावश्चेत् क्रियते कर्मकर्तृ प्रक्रियाम् आदाय कर्मत्करणतुल्यक्रिया इति सूत्रेण तन्नोचितम्। यथा तत्र आत्मनेपदं भवति तथैव अत्र यक् इत्यस्यपि विधानं स्यात्। अथ च चिण् इत्यस्यापि विधानं स्यात्। तेन तत्र तस्य स्थितिर्न भवेत्। अत एव अत्र अनेन सूत्रेण आत्मनेपद विधानं क्रियते। यदा अनेन सूत्रेण आत्मनेपद विधानं क्रियते तदा यक्षिणोः प्राप्तिरेव नास्ति, फलतः न कश्चन दोषः। अन्यथा अत्र दर्शयते भवः इत्यत्र अत्र यकादौ सति दृश्यते या दर्श्यते णिचि तत्र दर्श्यते इति एवं भवति। एवमेव आरोहति इति तत्र आरोह्यते इति रूपं स्यात्। एवं तत्र लुङ्लकारे
चिड़ प्रत्यय विधानम स्यात्। कर्म अतएव भाष्यकारः व्याख्याति कर्म कर्तृत्वा सिद्ध विचेत यक्षिणो निवृत्त्यर्थम इदम वक्तव्यम। अर्थात कर्तृकर्मणो रणे रणौ यत् कर्म णौ चेत सकर्ता नाध्यान इति यत् सूत्रम वर्तते तत्सूत्रम अत्र यक्षिणो निवृत्त्यर्थम वर्तते। अनेन आत्मपद विधाने सति यक्षिणो प्राप्तिर्न भवति इति एतस्य स्वरूपमस्ति। अत्रापि कश्चन विचारः उत्पद्यते यत् वस्तुतः यक्षिणो प्राप्तिर्भवितुमर्हति न वा इति तावद् विचारः। एतस्मिन् विषये वार्तिककारः कथयति न वा यक्षिणोः प्रतिषेधात् यक्षिणोः विधानं न भवति। कथं तस्य प्रतिषेधः भवति, केन प्रतिषेधः भवति, कथं वा प्रतिषेधः भवति इति तावद् विचार्यते। न वा एष दोषः किं कारणम् अत्रोच्यते यक्षिणोः प्रतिषेधात्। यक्षिणोः प्रतिषेधः भवति, प्रतिषिध्येते अत्र यक्षिणौ। कथं यक्षिणोः प्रतिषेधः भवति, यक्षिणोः प्रतिषेधे हेतुमणि ब्रुवामुपसंख्यानम् इति वार्तिकं वर्तते। हेतुमणिज विषये, श्री धातुः विषये, ब्रू धातु विषये यक्षिणोः प्रतिषेधः कथनीयः। अत्र णिच् प्रकरणं वर्तते। णिच् प्रकरणस्य सत्त्वात् अत्र यक्षिणोः प्रतिषेधः भवति। एतस्य व्याख्यानं विदधाति नागेशः। यद्दोष परिहाराय त्वया नियमार्थत्वं व्याख्यायते स यक्षिणोः प्राप्ति रूपो दोषो न एवंच अयुक्तम नियमार्थत्वम्। अर्थात अत्र एतस्य सूत्रस्य आवश्यकता नास्ति, यतोहि यक्षिणोः प्रतिषेधे सति सह दोषः न भवति। फलतः कर्मोत्कर्मण तुल्यग्रही इति सूत्रेणैव आत्मनेपदं स्यात्। अत्र हणे रणौ यत् कर्म णौ चेत् कर्ता सनाध्याने इति सूत्रस्य आवश्यकता नास्ति इति व्याख्यातवान्। अत्र पुनः उच्यते यस्तर्हि न हेतुमणिज तदर्थम इदं वक्तव्यं तस्य कर्मापदिष्टौ यक्षिणौ मा भूताम्। अर्थात चेत् अत्र हेतुमणिज एतस्य प्रवृत्तिर्न भवति तदर्थम इदं वक्तव्यम् एतत् सूत्रं स्यात्। तस्य कर्मापदिष्टौ यक्षिणौ मा भूताम्। यक्षिणौ कर्मापदिष्टौ न मा भूताम् एतदर्थं तद्भवतु। उदपुपुच्छत पुच्छं स्वयमेव अत्र चिड़ न भवेत् इति भाष्यकारस्य कथनं वर्तते। एतस्य व्याख्यानं कैयटः विदधाति। कथं पुनः अत्र अणौ कर्म विद्यते यावता पुच्छ शब्दो द्रव्यवचनः। एतस्य विषय कथयति यतोहि अत्र अणौ कर्म विद्यते यावता पुच्छ शब्दः द्रव्यवाची वर्तते। तत्र अत्र कथं कर्म भवति। अत्राहु अस्मिन्ने विषये पुच्छ शब्दः पुच्छ कर्मिकायाम् उदसन क्रियायां वर्तते। अस्मिन्ने विषये अर्थात एतस्मिन्ने विषये पुच्छ शब्दः अत्र कीदृशः वर्तते, पुच्छ कर्मिकायाम् उदसन क्रियायां वर्तते। तस्मात् स्वार्थे अत्र णिङ् प्रत्ययः वर्तते। ततः यदा भ्राम्यमाणं पुच्छं संस्कार वशात् चक्रमी भ्रमण क्रियायां भूतायां स्वातन्त्र्येण वीक्षते तदा पुपुच्छते इत्यात्ने पदमेव णिगन्तात् यथा स्यात् इत्येवमर्थम् इदं सूत्रं सम्पद्यते इति तत्र कथनं वर्तते। अर्थात् णिङ् विषये एतस्य तात्पर्यमस्ति। यतोहि णिङ् विषये यक्षिणोः प्रतिषेधः न भवितुमर्हति। तत्र अयं विचारः स्यात् एतदर्थम् एतत् सूत्रं चरितार्थं भवितुमर्हति तस्य तात्पर्यम्। एतस्मिन् विषये भाष्यकारः कथयति अत्रापि यथा भारद्वाजीयाः पठन्ति तथा भवितव्यं प्रतिषेधेन। अत्र कथयति भारद्वाजीयाः नाम अत्र एतत् कथनेन भरद्वाजस्य
मतस्य अनुयायिनः ये वैयाकरणाः यतो हि भारद्वाजोऽपि तत्र वैयाकरणरीते भारद्वाजस्य इति सूत्रमपि वर्तते। अत्र तस्मिन् विषये तस्य कथनं वर्तते यत् भारद्वाजीयाः पठन्ति भवितव्यं प्रतिषेधः, तात् प्रतिषेधः तत्र भवति यक्षिणो प्रतिषेधे णीश्रन्थि ग्रन्थि ब्रूयाम् आत्नेपदकर्मकाणाम् उपसंख्यानम् इति सम्पूर्णस्य वार्तिकस्य स्वरूपं वर्तते। तृणी इत्यनेन यथा णिचः ग्रहणं भवति तथैव णिगाग्रहणमपि कर्तुं शक्यते इत्यस्य तात्पर्यं वर्तते। स च अवश्यं प्रतिषेधः आश्रयितव्यः भाष्यकारः कथयति। अत्र वार्तिककारः कथयति इत्यर्थः हि यत्र नियमः ततोऽन्यत्र प्रतिषेधः। किं तात्पर्यम् एतस्य ग्रन्थस्य? तदा उच्यते यत् अनुच्यमाने हि तस्मिन् अन्यत्र नियमः ततोऽन्यत्र तेन यक्षिणोः प्रतिषेधः इति वक्तव्यः। अनुच्यमाने हि तस्मिन् यदा एतत्सूत्रं नोच्यते तदा एतस्मिन् यत्र नियमः अनेन सूत्रेण अर्थात अणेरणो इत्यादि सूत्रेण यत्र नियमः ततः अन्यत्र तेन यक्षिणोः प्रतिषेधो वक्तव्यः। एतस्य अन्यत्र विषये यक्षिणोः प्रतिषेधः वक्तव्यः। यथा गणयति गणं गोपालकः, गणयति गणः स्वयमेव इत्यादिषु अस्थलेषु। गणयति गणः गोपालकः, गणयति गणः स्वयमेव अर्थात यत्र णिच वर्तते तत्र किं नाम तत्र स्वार्थिकात् णिजन्तात् यत् एतादृशं स्वरूपं वर्तते। तो स्वार्थिकात् णिजन्तात् यत् एतादृशं स्वरूपं वर्तते तस्मिन् विषये यक्षिणोः प्रतिषेधः कथनीयः। यथा गणधातुः गणसंख्याने अयं धातुः चूरादिगणे पठितः गणयति गणं गोपालकः इति रूपं तस्य सम्पद्यते। तदा गणयति गणः स्वयमेव इति यत्र एवं भूतः कुत्रापि विचारः भवति तत्र एतस्य सूत्रस्य वार्तिकस्य यक्षिणोः प्रतिषेधे वक्तव्यः इति वार्तिकस्य भवति, अत्र तु न भवति। अर्थात एतस्मिन् विषये तत्सूत्रस्य प्रवृत्तिरेव जायते। गणहणौ एव कर्म अणौ एव कर्ता इत्यस्य नियमस्य व्यापारस्यणात् णिस्रन्थि ग्रन्थीति वक्तव्यः एव प्रतिषेधः। तस्यैवं व्यापकार्थत्वात् तत्र नार्थः अनेन सूत्रेण अर्थात् तत्र एतस्य सूत्रस्य विषये तस्य प्रवृत्तिर्न भवति। अतः पुनः कर्मद्भावः कथं पुनः अत्र कर्मद्भावः प्राप्नोति इति प्रश्नः भवति। यावता कर्मस्थभावकानां कर्मक्रियाणां च करोद्भावः विधीयते तावत् तत्र कर्मद्भावः भवितुमर्हति इति एतस्य विचारः सञ्जातः। गणनं च संख्यानिमित्तकः। गणनं कथं भवति? संख्यया भवति। परिच्छेदः ज्ञानविशेषः कुत्र वर्तते? कर्तरि वर्तते। अतः अत्र कर्मस्थक्रिया कर्मस्थभावकानां क्रियाणां तत्र कर्मद्भावः भवति। अत्र कथं कर्मद्भावः स्यात्? यतो हि अत्र यः तत्र वर्तते संख्यानिमित्तकः परिच्छेदः ज्ञानविशेषः कर्तरि वर्तते। कर्मस्था क्रिया एषा नास्ति, अतः अत्र कर्मद्भावः न भवितुमर्हति इति कस्यचित् प्रश्नः उच्यते। नैष दोषः भागशः अवस्थानेपि गणिर्वर्तते। भागशः अवस्थानेपि भागशः तत्र अवस्थानेपि गणिः कर्मणि वर्तते। तत् एवं तत्र कथनं वर्तते भगवतः कैयटस्य भागशः अवतिष्ठानं गणं गोपालकः अवस्थापयति। भागशः अवतिष्ठमानं तत्र गणं गोपालकः अवस्थापयति। तत्र अनुकूलात् गणस्यैव
कर्तृत्व वीक्षायाम अस्ति कर्मस्थ भावकत्वात् अत्र कर्मभावः भवितुमर्हति इति एतस्य तात्पर्यं जायते। एतस्यैव कैटस्य समर्थनम् अत्र नागेशभट्टोऽपि कृतवान्। आत्मनेपदस्य च आत्मनेपदस्य प्रतिषेधो वक्तव्यः गणयति गणः स्वयमेव। अत्र आत्मनेपदं न भवतु एतदर्थमपि एतस्य सूत्रस्य आवश्यकता वर्तते। एतस्मिन् विषये पुनः अत्र वार्तिककारः कथयति, अत्र आत्मनेपद प्रतिषेधार्थं तु पूर्वं तत्र आत्मनेपदस्य च प्रतिषेधो वक्तव्यः गणयति गणः स्वयमेव इति अत्र आत्मनेपदस्य प्रतिषेधः भवतु एतदर्थम् अत्र सूत्रं भवतु न प्रतिषेधः भवतु इति विषये चिन्तनमस्ति। अत्र यः सूत्रारम्भवादी स कथयति असु तर्हि अत्र आत्मनेपद प्रतिषेधार्थम् एतत् सूत्रं भवति, अत्र आत्मनेपद अत्र न भवितुमर्हति। आत्मनेपद प्रतिषेधार्थम् इदं वक्तव्यं गणयति गणः स्वयमेव इत्यादि। यतो हि तत्र अणौ कर्मणः अणौ कर्तृत्वे आत्मनेपदं यथा स्यात् अणौ तु कर्मणः अणौ कर्तृत्वे मा भूत् एतदर्थम् एतत् सूत्रम् अणौ यत् कर्म अणौ चेत् सकर्ता नाध्याने इति सूत्रम् अस्तु इति विचारः। उच्यते इष्यते एव अत्र आत्मनेपदम्। अत्रात् गणयति गणः स्वयमेव इत्यत्र गणयते गणः स्वयमेव इति रूपेण तत्र आत्मनेपदम् इष्यते एव अत्र आत्मनेपदम्। एतस्य विषये भाष्यकारस्य यत् कथनम् इष्यते एव अत्र आत्मनेपदम् इत्यस्य व्याख्यानं तत्र नागेशः विदधाति। कर्मवद् भावेन इत्यर्थः। यत्र कर्मवद् भावः भवति तदा भवति आत्मनेपदम्। एवञ्च इष्टव्यावर्तकता सूत्रस्य नोचिता एवञ्च गणयते गणः स्वयमेव इत्येव रूपं वर्तते इति अत्र उच्यते भाष्यकारेण किम् इष्यते एव आवश्यक प्राप्नोत्यपि। अर्थात इष्यते अथवा तत्र आत्मनेपदस्य प्राप्तिरपि भवति। केवलम् इष्यते इत्येव कथनं वर्तते भवतः। उष्यते च प्राप्नोति चेति भवति। कथम् अणौ इति कस्य इदम् अणेर्ग्रहणम् यस्मात् अणेः प्राक् कर्म वा कर्ता वा विद्यते। अणौ इत्यत्र कस्येदम् अणेर्ग्रहणम् कस्येदम् अणेर्ग्रहणम् अर्थात् अत्र स्वार्थिकस्य अणेर्ग्रहणम् आहुषित हेतुमतः अणेर्ग्रहणम् कस्य ग्रहणम् अत्र वीक्षते। यस्मात् अणेः प्राक् कर्म वा कर्ता वा विद्यते। प्राक्कर्म भवति कर्ता विद्यते न चैतस्मात् अणेः प्राक्कर्म कर्ता विद्यते। अर्थात यह स्वार्थिका नीचे वर्तते तस्मात् अणेः प्राक्कर्म कर्ता वा न विद्यते इति करेहि। एवं अतः अत्र अस्य प्राप्तिर्भवितुमर्हति। एवं यः भवति सः तत्र तस्य मते अर्थात् सूत्र प्रत्याख्यानवादी मते एतस्य कथनं वर्तते। यः अत्र सूत्रस्य समर्थकः वर्तते सः कथयति इदं तर्हि प्रयोजनम् अनाध्याने इति वक्ष्यामि। इह माभूत स्मरति वनुगुल्मस्य कोकिलः स्मरत्येवं वनुगुल्मः स्वयमेव इत्यत्र न भवेत्। एतदर्थम् एतस्य बाधनाय अणेरणौ यत् कर्म अणौ चे सकर्ता नाध्याने इति सूत्रस्य आवश्यकता वर्तते इति व्याख्यातवान् तत्र भगवान् भाष्यकारः। एतस्मिन् विषये कैयटस्य तत्र कश्चन विचारः वर्तते तत् कथयामः। न च अनिर्दिष्ट विषयः प्रतिषेधता शक्यते विधातुम् इति सर्वमेव सूत्रं क्रियते। अर्थात केवलम् अनिर्दिष्ट विषयस्य कथनं न भवति संपूर्ण सूत्रस्य कथनम् आवश्यकमस्ति। वनगुल्मस्येति कर्म उपलक्षणमेतत्
अत्र हि वनगुल्मस्य शेषत्वेन विवक्षितत्वात् कर्मत्वाभावः, शेषत्वेन विवक्षितत्वात् कर्मत्वाभावः, तस्मात् स्मरति वनगुल्मम् इति प्रदर्शनीयम्, अर्थात वनगुल्मस्य इति न भवतु, वनगुल्मम् इति भवतु इति कथनीयम्। स्मरत्येनम् इति इत्यस्मिन् विषये वदति एतदपि उपलक्षणम्, अत्र हि एनम् इति कर्मणः सद्भावात्, एनम् इति कर्मणः कर्म अत्र वर्तते। कर्मत्कर्मणा इति वचनात् कर्मद्भावस्य प्राप्तिर्नास्ति, नापि आत्मनेपदस्य कर्मांतर सद्भावात्, तस्मात् स्मरति वनगुल्मः स्वयमेव इति प्रदर्शन स्मारयति स्मरयति वनगुल्मः वनगुल्मः स्वयमेव इति तत्र व्याख्यानं स्यात् इति कथनमस्ति एतस्य तत्र कैयटस्य। एतस्मिन् विषयेपि तत्र प्रत्याख्यानवादी यद्व्याख्यान प्रख्यातवादिनः यद्व्याख्यानं वर्तते भाष्यकारस्य एतदपि नास्ति प्रयोजनम्। कर्मापदिष्टा विधयः कर्मस्थभावकानां कर्मस्थ क्रियाणां वा भवन्ति, कर्तृस्थभावकश्चायम्, अर्थात अत्र स्मरति वनगुल्मं कोकिलः अथवा स्मरति वनगुल्मस्य कोकिलः इत्यादि विषये एतत् सूत्रस्य प्राप्तिरेव नास्ति। कथं कर्मापदिष्टाः विधयः कर्मस्थभावकानां कर्मस्थ क्रियाणां भवन्ति, अर्थात कर्मस्थभावकानां तत्र कर्मस्थ क्रियाणामेव कर्मादिष्टा विधिया भवन्ति। अतः अयं यः वाक्य विशेषः सः कर्तृस्थभावकः वर्तते, न तु कर्मस्थभावकः। अतः अत्र एतत् सूत्रस्य प्राप्तिरेव नास्ति। एतस्मिन् मते यः सूत्रवादी वर्तते सः कथयति एवं तर्हि सिद्धे यत् अनाध्याने इति प्रतिषेधं शास्ति तद् ज्ञापयति आचार्यः भवत्येवं जातीयकानाम् आत्मनेपदम्, अर्थात यदा एवं भवति अनाध्याने इति कथनं यद् वर्तते तत्र सूत्रकारस्य, तत्र अनाध्याने इति कथनं यद् वर्तते तेन अनाध्याने इति कथनेन जायते यत् एवं जातीयकानाम् आत्मनेपदम्, अर्थात यत्र कर्तृस्थ भावकः तत्र यत्र क्रियाविशेषः भवति तत्रापि यत्र एतस्य प्रवृत्तिर्जायते। एवं किमेतस्य ज्ञापने प्रयोजनं? पश्यन्ति भृत्या राजानं दर्शयते भृत्यान् राजा अत्र आत्मनेपदं सिद्धं भवति। एतदर्थम् एतत् सूत्रम् आवश्यकं जायते। एतस्य व्याख्यानं कैयटः कथयति विदधाति येषाम् अण्यन्तानां यत् कर्म तेषाम् अण्यन्तानां यदा सकर्ता तदा कर्तृस्थ भाव क्रियत्वेपि आत्मनेपदं भवति इत्यर्थः। अर्थात येषाम् अण्यन्तानां यत् कर्म तेषाम् अण्यन्तानां यदा सकर्ता भवति तदा कर्तृस्थ क्रियात्वेपि अत्र आत्मनेपदस्य विधानं भवति। यथा अत्र उदाहरणं दत्तं वर्तते भगवता भाष्यकारेण पश्यन्ति भृत्या राजनम् इत्यादि। एवं च पूर्वता भाष्यकारेण सूत्रमेतद् विध्यर्थम् इत्यर्थात् उक्तं भवति, अर्थात ये सूत्रं विध्यर्थं भवति इति भाष्यकारेण उच्यते। तेन आरोहते हस्ति इत्यादौ अपि अनेन आत्मनेपदं सिद्धं भवति। तथा हि रुहिर्गतिर्विशेषवचनः इति भाष्यकारेण उच्यते यद्धितु परं छन्दसि इत्यत्र भाष्ये। एवं च कर्तृस्थ क्रियात्वात् नास्त्यत्र कर्मद्भावः इति यत् कथनं वर्तते कस्यचित् तन्न समीचीनम्। एवं हि चारुह्यते हस्ति स्वयमेव इति ये कर्मद्भाव प्रदर्शयन्ति ते न्यायं भ्यासं च बाधमाना अवधीरणीयाः, अर्थात तस्मिन् मते अत्र न्यायस्य भाष्यकथनस्य चापि तत्र कथनं तत्र बाधः भवेत् तस्य कथनस्य यदि कृत्वा भाष्यानुसारेण कर्तृस्थभावका क्रिया यत्र वर्तते कर्मस्थभावका यत्र क्रिया वर्तते उभयत्र तत्र आत्मनेपदस्य विधानं भवति। अनेन भाष्यप्रयोगेण ज्ञायते।
अतएव अत्र हरिकारिकापि दर्शिता विशेष वचनम यत्र क्रिया तत्र व्यवस्थिया क्रिया व्यवस्थात्मन्येषां शब्दैरेव प्रकल्पिता इत्युक्तं वर्तते। तो विशेष दर्शनेन शब्दार्थानुसारेण वा तास्थ्यं कल्प्यते। कर्मस्वभावकत्वं कर्तृस्वभावकत्वं तत्र कल्प्यते क्रियायाः। एतच्च कारणद्वयम् आरोहणस्य कर्तृसतां प्रतिपादयति न कर्मसतां प्रतिपादयति। तथा ही हस्तिनम् आरोहयति आरोहति वृक्षम् आरोहति पर्वतम् आरोहति इत्यादौ कर्म भेदेपि नारोहण स्वरूप भेदः प्रतीयते। आरोहण क्रिया सैव वर्तते न चैतेषु प्रयोगेषु क्रियाकृतः कर्मणि कश्चित् विशेषः दृश्यते न भवति। तत्र दर्शनेन आरोहणेन कश्चित् विशेषः भवति। धातुना च कर्तृगतैव क्रिया प्रतिपाद्यते। अत्रापि न तु कर्मगता प्रक्रिया प्रतिपाद्यते। केवलं कर्मणः कारकत्वात् अवश्यं क्रियाया भाव्यम्। अत्र केवलं कर्मणः कारकत्वात् अवश्यं क्रियया भाव्यम् अर्थात क्रिया एव तत्कारकत्वम् उपपद्यते संपद्यते। क्रियाजनकत्वं कारकत्वम् इत्यस्य निवसत्वात् अतः तेन क्रिया अनुमीयते। अत्र सर्वाणि हि कारकाणि स्वं स्वं व्यापारम् अनुतिष्ठन्ति। यानि यानि कारकाणि सन्ति तानि सर्वाणि स्वं स्वं व्यापारम् अनुतिष्ठन्ति प्रधान क्रियां सम्पादयन्ति इति बहुवक्तव्यश्चायम् अर्थः किंचित् प्रकृतोपयोगात् उक्तं प्रकृतानुसारामः दर्शयते भृत्यान् राजा राजा इति तत्र तादृशं वचनं वर्तते भगवतः भाष्यकारस्य। एतस्मिन् विषये कैयटः तत्र अनुपपत्तिमपि पूर्वम् उत्थाप्यते अनन्तरं समादधाति। ननु कर्मान्तर सद्भावात् आत्मपदेन न भाव्यम्। तत्र तदेव कर्म यत् कर्ता स्यात् तदु कर्मान्तरं वर्तते तदा कथम् एतस्य प्राप्तिर्भवति उच्यते। अस्मादेव उदाहरणात् भाष्यकारस्य अभिप्रायः पूयते। अनन्तावस्थायां ये कर्ति कर्मणि तद्व्यतिरिक्त कर्मान्तर सद्भावे आत्मपदं न भवति यदा स्थलम् आरोहयति मनुष्यान् इति अत्र न भवति। इह तु अण्यन्तावस्थायां कर्तॄणां भृत्यानां णौ कर्मत्वं भवति एव आत्मपदं येन स्मरत्येनं बलगुल्मः स्वयमेव कोकिलस्य कर्मत्वेपि प्रत्युदाहरणं युज्यते। एवं रीत्या भगवता भाष्यकारेण एतस्य सूत्रस्य समर्थनं विहितं तेन एतस्य सूत्रस्य प्रत्याख्यानं न भवति। अनन्तरं तत्र एकं वार्तिकं वर्तते। आत्मनः कर्मत्वे प्रतिषेधः। आत्मनः कर्मत्वे प्रतिषेधो वक्तव्यः। यदा तत्र आत्मा एव कर्म भवति तदा अत्र न भवति। यथा हन्ति आत्मानम् एवं तत्र प्रयोगः वर्तते। घातयति आत्मा इत्येव वर्तते। घातयते आत्मा इति न भवति। अर्थात् णौ इति सूत्रेण अत्र घातयते आत्मा इत्यस्मिन् विषये आत्मपदस्य निम्नं न भवति। प्रश्नः भवति किम् एषः वार्तिकविशेषः वक्तव्यो वा आत्मनः कर्मत्वे प्रतिषेधः स तर्हि वक्तव्यः इति प्रश्नः। उच्यते नवाण्यन्तेऽन्यस्य कर्तृत्वात्। उच्यते न वा वक्तव्यः। कथं न वक्तव्यः? ण्यन्ते अन्यस्य कर्तृत्वात्। ण्यन्तावस्थायां तत्र कर्ता अन्यः भवति। ण्यन्ते अन्यस्य कर्तृत्वात्। अन्यत् अन्यदत्राण्यन्ते कर्म अन्यत् अत्र अण्यन्ते कर्म अन्योण्यन्तस्य कर्ता। अत्र किमस्ति? देवदत्तः आत्मानं हन्ति इति तत्र वर्तते। घातयति आत्मा अत्र यदा अत्र कर्मणः कर्तृत्वेन विवक्षा भवति इत्यस्मिन् विषये तदा अयम् उच्यते ण्यन्ते अन्यस्य कर्तृत्वात्। ण्यन्ते अन्यः कर्ता भवति। अण्यन्ते तत्र अन्यत् अत्र अण्यन्ते कर्म अन्यः ण्यन्तस्य कर्ता। ण्यन्तस्य कर्ता अन्यः अण्यन्ते कर्म अन्यः
कथम अत्र यतोहि अत्र देवदत्तः आत्मानं हन्ति इति वाक्यम्। अन्यत्र तत्र घातयति आत्मा इत्यत्रापि आत्मशब्दः एव वर्तते। तर्हि कथं भवान् कथयति यत् अण्यन्तावस्थायां यत् कर्म वर्तते, अण्यन्तावस्थायां यत् कर्म वर्तते तत् यद् अण्यन्तावस्थायां यत् कर्म वर्तते तत् अण्यन्तावस्था यदा कर्ता भवति तदा तत्र आत्मनेपदम्। अत्र तु आत्मशब्द एव तत्र अण्यन्तावस्थायां कर्म भवति, स एव शब्दः आत्मशब्दः अण्यन्तावस्थायां कर्ता भवति। कथं भवान् वक्ति यत् अण्यन्ते अन्यस्य कर्तृत्वात् अन्यत्र अन्यत् अत्र अण्यन्ते कर्म अन्यः अण्यन्तस्य कर्ता भवति इति कथम् उच्यते? द्वौ आत्मानौ, अंतरात्मा शरीरात्मा च। अत्र आत्मा द्वयम्। तो अंतरात्मा तत्कर्म करोति येन शरीरात्मा सुख दुखे अनुभवति। अंतरात्मा यत् तत्कर्म करोति येन शरीरात्मा सुख दुखे भवति। अत्र देवदत्त इत्यनेन शरीरात्मा, तत्र अंतरात्मा, आत्मा इत्यनेन शरीरात्मा। तो देवदत्तः आत्मनः हननं न करोति, अपितु अंतरात्मा शरीरात्मानं हन्ति इति कृत्वा अत्र शरीरात्मा तत्र कर्म भवति। अत्र तथैव अत्र स एव कर्ता अत्र उच्यते, तत्कर्म अत्र नास्ति इत्यर्थः। अर्थात अंतरात्मा तत्कर्म करोति येन शरीरात्मा सुख दुखे अनुभवति। शरीरात्मा तत्कर्म करोति येन अंतरात्मा सुख दुखे अनुभवति। अत्र किं जातम्? अत्र आत्मा आत्मानं हन्ति। अत्र आत्मा इत्यनेन अंतरात्मा। अत्र कर्मत्वेन विवक्षितं यद् वर्तते तत्र शरीरात्मा। फलतः अत्र शरीरात्मा एव कर्म वर्तते। अत्र तु घातयति आत्मा इत्यत्र यः आत्मशब्दः वर्तते सः अंतरात्मा परः न तु शरीरात्मा परः इति कृत्वा तस्य भिन्नत्वात् तत्र न भवति इति तस्य व्याख्यानम्। एतस्मिन् विषये कैयटः सम्यक् विचारयति। वस्तुतः एव अत्र आत्मभेदो न तु एकस्यैव कर्मत्वं कर्तृत्वं च। वस्तुतः अत्र आत्मभेदः, एकः एव आत्मशब्दः अत्र कर्मत्वेन कर्तृत्वेन वीक्षितः नास्ति, अपितु भिन्नत्वं वर्तते। न तु एकस्यैव कर्मत्वं कर्तृत्वं च। अंतरात्मा सांख्य पक्षे अंतःकरणम् अंतरात्मा, तस्यैव कर्तृत्व संभात पुरुषस्य अकर्तृत्वात्। नैयायिकादीनां मते पुरुषस्य कर्तृत्वात् स एव अंतरात्मा विवक्षितः। एवं तत्र विचारितं भवति। शरीरात्मा सुख दुःख, शरीरात्मा शरीरस्य अचेतनत्वात् सुख देह हेतुभ्यां शरीरं संबध्यते इति व्याख्येयम्। एतस्य विषये तत्र उद्योतकारः नागेशभट्टः किञ्चित् स्पष्टतया व्याख्याति। अयं भावः शरीरात्मा कर्म अहं काण इत्यादि व्यवहारेणापि शरीरेपि लोकानाम् आत्मवत् प्रत्ययात् शरीरात्मा इति न विरुद्धम्। यथा अहं काणः, तो अत्र काणत्वं शरीरे वर्तते न तु तत्र अंतरात्मनि। अतः अत्र शरीरेपि लोकानाम् आत्मव्यव प्रत्ययात् शरीरात्मा इति न वर्तते। अंतरात्मा कर्ता, शरीरात्मनि कर्तृत्वस्य लौकिकैः अपि वर्तते। अंतरात्मा शरीरात्मनं हन्ति इति एतस्य विषये अत्र विचारः भवति। तद् एतन्मते पुरुषस्य पुष्करपलाशनिलेपत्वात्, पुरुषस्य अर्थात् अंतरात्मनः तत्र कर्तृत्वात् अनाश्रयत्वात्, तत्र सांख्यमतस्य अनाश्रयणं न भवति। अत्र पुरुषस्य जीवस्य इति वर्तते। पुरुष मते पुरुषस्य कर्तृत्वात्, नैयायिकानां मते तु पुरुषस्य कर्तृत्वात्, पुरुषस्य जीवस्य कर्तृत्वात् सैव अंतरात्मा विवक्षितः वर्तते इति तात्पर्यम्। भाष्ये अत्र आत्मद्वये पक्षे अंतरात्मा इत्यादिना उक्तं वर्तते। तो धर्मार्थ रूपम यत् पूर्व संचितं कर्म तत्फलम पादादि सौष्ठवाद्यनुभवति
लौकिक व्यवहारात् पूर्वकृतं कर्म ममाधिरूपेण बाधते इति व्यवहाराच्चापि इति भावात् अत्र शरीरात्मनः कर्म चेष्टादि रूपं सुख दुःख जनकम् इति वर्तते। एकस्यैव आत्मनः कक्षान्तरे कर्तृत्वम् इति नास्ति अपितु भिन्नत्वं तयोः वर्तते। फलतः अत्र कर्तृत्वभेदात् कर्मत्वभेदात् अत्र अनेन सूत्रेण प्राप्तिर्न भवितुमर्हति। फलतः अत्र आत्मनः कर्मत्वे प्रतिषेधः इत्यस्य वार्तिकस्य आवश्यकता नास्ति। ऋणेन यत्कर्म ऋणौ चेत् सकर्ता न ध्याने इति सूत्रमपि अस्माभिः स्वीक्रियते एव। एतस्य सूत्रस्य स्वीकारे न कश्चन दोषः न च एतस्य उदाहरणानां तत्र कर्तृकर्म कर्मत्कर्मणतुल्यक्रिया इति सूत्रेण तस्य सूत्रस्य तत्र स्थितिः भवितुं नार्हति, तस्य उदाहरणं सिद्धिः न भवितुमर्हति। फलतः एतत् सूत्रम् आवश्यकम् इति भगवता भाष्यकारेण सम्यक्तया प्रतिपादितं वर्तते। अत्र एतस्य सूत्रस्य भाष्यमपि सम्बध्यते। अद्य तत्र यः विचारः तस्याः पूर्णता भवति। अस्तु, सर्वेभ्यो नमः। अत्र विरम्यते। जयतु भारतं, जयतु संस्कृतम्।